नमः। हरिः ओम्। अथ पञ्चामृतस्नानमन्त्राः। अथ क्षीरस्नानम्। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णिजम् भवावाजस्य सङ्गथे। क्षीरस्नानं समर्पयामि शुद्धोदकेन स्नपयिष्ये। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः। शुद्धोदकस्नानं समर्पयामि अथ दधिस्नानम्। ॐ दधिक्राम्णो अकालिशन् जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्रण आयुर्गुक्षितारिषत्। दधिस्नानं समर्पयामि अथ शुद्धोदकस्नानम्। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। शुद्धोदकस्नानं समर्पयामि अथ आद्यस्नानम्। ॐ शुक्रमहित्योतिरसितेजोसितेजोवस्वभितोत्पुनात्मच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः। आद्यस्नानं समर्पयामि अथ शुद्धोदकस्नानम्। ॐ अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। शुद्धोदकस्नानं समर्पयामि अथ मधुस्नानम्। ॐ मधुमाता हृतायते मधुक्षरन्ति सिंहवः मधुनस्तमुदाशसि मधुमत्पामहेशुनिरजः मधुद्योरस्तुनस्तिता मधुमानो मनस्पतिर्मधुमानुमस्तु सूर्यः। दीर्घावो भवन्तु नः। मधुस्नानं समर्पयामि अथ शुद्धोदकस्नानम्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शुद्धोदकस्नानं समर्पयामि अथ शङ्करास्नानम्। ॐ स्वागं पवन्तदिव्याय जन्मने स्वादुमित्राय सुहवीतु नाम्ने स्वादर्मित्राय वरुणाय वाजवे बृहस्पतये मधुमाङ्गदाभ्यः। शर्करास्नानं समर्पयामि अथ शुद्धोदकस्नानम्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोचनाय तस्माद् समर्पयामि नागेन्द्रहाराय त्रिलोचनाय अस्माकराय महेश्वराय नित्याय शुद्धाय निगमपुष्पदाय तस्मै नकाराय शंकर
अस्माङ्गरागाय महेश्वराय विद्याय शुद्धाय धीमहि तस्मै गजाननाय नमः शिवाय हविष्मन्तो नमसा विधेमते अथ दूर्वोदकस्नानम् काण्डात् प्ररोहन्ति परुषः परी एवानो दूर्वे प्रतनुसहस्रेण शतेन च अथ शुद्धोदकस्नानम्